हेलो फ्रेंड्स, ମୋର यूट्यूब चैनल आपको स्वागत है। और ମୋର୍ ମାମୁଁ ଆଜି ଆସୁଛନ୍ ଆଉ ଦେଖବ ତୁମେ କେନ୍ତା ମନ୍ତ୍ର ଗାଏସନ୍ ମାମୁଁ, ଆଉ ତାଙ୍କନୁ ଟିକେ ଶୁଣମା କେନ୍ ପ୍ରକାର ମନ୍ତ୍ର ଯେ ଆଉ ଶୁନିକା ତୁମେ ଫିଦା ହେଇଯିବ। ମାମୁଁର ପୁରେ ବରଷ ଏକ୍ସପିରିଏନ୍ସ ଅଛି। ଶୁଣବ, ଶୁନିକେ ଦେଖମା ଆଉ ଜାନମା କେନ୍ତା ମନ୍ତ୍ର ଗାଏସନ୍ ଯେ ଚଞ୍ଚନେ ଯିବା। ଦେଖ, କପେ ଦେଲେ ମନ୍ତ୍ର ଗାଇ ଶୁଣବ, ଦେଖ। ଆଉ ଆଗେ ବି ଆମେ ଭିଡ଼ିଓଟେ ଦେଖମା ଆଉ ଭିଡ଼ିଓ ଦେଖିକିରା ଶୁଣମା। ଟିକେ ଶୁନି ସାରିଲା ବାଦ ଆମେ ଡିସାଇଡ୍ କରବା କେନ୍ତା ହେବା କେନ୍ତା ନାଇଁ। ଚାલો। ବତ ହାଲ ଚାଲ। हैं? ହାଲ ଚାଲ ବତ। एकदम सब ଭଲ ଛେ। ତାଜା ତାଜା। ତୋର କହ। ମୋର ବି ଠିକ ଠାକ। ହେଲେ କେତେ ଦୂର ଗମନ ହେଇଥିଲ? ଏ ଝାରସୁଗୁଡ଼ା ଯାଇଥିଲି। ଝାରସୁଗୁଡ଼ା ଗାଇ ଦିଅ। ହେଇଯାଉଛି। ଥକି ଗଲା ବାଗି ଲାଗୁଛି ଆଜି ମାମୁଁ। हैं? ଥକି ଗଲା ବାଗି ଲାଗୁଛି ଆଜ। ଡାଇରେକ୍ଟ ପହଞ୍ଚି। କେନୁ? ଯା ଝାରସୁଗୁଡ଼ା ନ। ଆରେ ଏଇଟା ରହିଯିବା ନା ଗୋଟେ ଭିଡ଼ିଓଟା। ଭିଡ଼ିଓ ହଉଛି। ଭିଡ଼ିଓ ହଉଛି ମାମୁଁ। ଛତି ଭଲସେ ଖାଉ। ଚତି କି କାଣା ଆଜି ତ? रुद्राय पंसार रुद्राय पंसार रुद्राय दुर्गा वृक्षाणि पुष्पाणि वसत्। ॐ शुक्लामरं शशिवर्णं चतुर्भुजं पदं ध्यायं दानिपान संपृष्टं यजमानं सतिवन्तु। ॐ अम्बिकाय आसनमन्त्रम्, अम्बिकाय पादसनमन्त्रम्, अम्बिकाय अर्घ्यं स, अम्बिकाय पायतनम्, अम्बिकाय गन्धनम्, अम्बिकाय दपं स, अम्बिकाय दीपं स, अम्बिकाय दुर्गा वृक्षाणि पुष्पाणि वसत्। ॐ शुक्लं शशिवर्णं चतुर्भुजं पदनं ध्यायं दानिपान संपृष्टं यजमानं सतिवन्तु। ओम भास्कराय आसन मंत्रम, भास्कराय पादसन मंत्रम, भास्कराय अर्घ्यम स, भास्कराय पायदनो, भास्कराय गन्धनम, भास्कराय ध्रुवं स, भास्कराय ध्रुवं स, भास्कराय दुर्गावतकानि यजमानं सुध्रुवम्। ओम नक्रदेवता आसन मंत्रम, नक्रदेवता पादसन मंत्रम, नक्रदेवता अर्घ्यम स, नक्रदेवता पायदनो, नक्रदेवता गन्धनम, नक्रदेवता ध्रुवं स, नक्रदेवता ध्रुवं स, नक्रदेवता दुर्गावतकानि पुष्पाणि। ओम शुक्लं शशिवर्णं चतुर्भुजं पदनं ध्यायं ଦାନପାନ ସଂସ୍କୃତಂ। ଓମ୍ ନିଜର ଇଷ୍ଟ ଦେବତା ଆସନ ମନ୍ତ୍ର, ଇଷ୍ଟ ଦେବତା ପାଦସନ ମନ୍ତ୍ର, ଓମ୍ କୁଳ ଦେବତା ଆସନ ମନ୍ତ୍ର, କୁଳ ଦେବତା ପାଦସନ ମନ୍ତ୍ର, ଓମ୍ ବ୍ରହ୍ମା ସଲିତ ଦେବତା ଆସନ ମନ୍ତ୍ର, ବ୍ରହ୍ମା ସଲିତ ପୂର୍ଣ୍ଣ ପାତ୍ର ଦେବତା ଆସନ ମନ୍ତ୍ର, ପୂର୍ଣ୍ଣ ପାତ୍ର ଦେବତା ପାଦସନ ମନ୍ତ୍ର, ଓମ୍ ବଳଭଦ୍ର ସୁଭଦ୍ରା ଜଗନ୍ନାଥ ଆସନ ମନ୍ତ୍ର, ବଳଭଦ୍ର ସୁଭଦ୍ରା ଜଗନ୍ନାଥ ପାଦସନ ମନ୍ତ୍ର, ବଳଭଦ୍ର ସୁଭଦ୍ରା ଅର୍ଘ୍ୟଂସ, ବଳଭଦ୍ର ସୁଭଦ୍ରା ଜଗନ୍ନାଥ ଦୁର୍ଗାବତୀ ଖାଣି ପୁଷ୍ପାଣି ବସା। ଓମ୍ ଶୁକ୍ଲା ଶୁକ୍ଲବର୍ଣ୍ଣ ଚତୁର୍ଭୁଜं वदनं ध्यायं दानपानि संस्कृतं यजमानं सुखिवन्तु। ओम राधाकृष्ण आसन मंत्रम, राधाकृष्ण पादासन मंत्रम, राधाकृष्ण अर्घ्यं स, राधाकृष्ण पायदनं, राधाकृष्ण गन्धनम, राधाकृष्ण धर्मं स, राधाकृष्ण राधाकृष्ण विद्यं बाबुदकानि कृतान्। ओम शुक्ला शशिवर्णं चतुर्भुजं वदनं ध्यायं दानपान संस्कृतं यजमानं। ओम लक्ष्मीनारायण आसन मंत्रम, लक्ष्मीनारायण पादासन मंत्रम, लक्ष्मीनारायण अर्घ्यं स, लक्ष्मीनारायण पायदनं, लक्ष्मीनारायण गन्धनं, लक्ष्मीनारायण धर्मं स, लक्ष्मीनारायण स, लक्ष्मीनारायण भी दुर्गावदकानि पुष्पाणि। ओम लक्ष्मी सरस्वती आसन मंत्रम, लक्ष्मी सरस्वती पादसन मंत्रम, लक्ष्मी सरस्वती अर्घ्यम स, लक्ष्मी सरस्वती पायदनम, लक्ष्मी सरस्वती गंधनम, लक्ष्मी सरस्वती दुर्गावदकानि पुष्पाणि। ओम मंत्रहीनं क्रियाहीनं भक्तिहीनं धनार्दनं यत्पूजितमया देवं परिपूर्णे तदस्तमे। गुरु ब्रह्म गुरु विष्णु गुरुदेव महेश्वर साक्षात् गुरु ब्रह्म तस्मै श्री गुरुभ्यो नमः। ॐ सन्तकारं भुजगशयनं पद्मनाभं सुरेश्वरं विश्वधारं गगनसदृशं मेघवर्णं सुभगं लक्ष्मीकान्तकं जगद्धानकं वन्दे विष्णुं भवभयं सकलसुन्दरं। हरि ओं हरि ओं सप्तसंगतं सत्परिवार। ओम आयुर्देहि कुशोदेहि श्रियादेहि पुनर्वच पुत्र पवित्र धने जने गोलक्ष्मी परिपूर्ण कर। फलं पुष्पमया देवं नारिकेलं सुदक्षिणा सहित समर्पयामि कर दे, चिंता कर दे। ହୁଁ ହୁଁ ଠିକ ଠିକ ଠିକ। तो ଠିକ। जैसे उल्टा तो देते। हाँ। उल्टा तो देते, उल्टा। ହଁ, ଉଲ୍ଟେ ଦଉଛେ, ଉଲ୍ଟେ ଦଉଛେ, ଉଲ୍ଟେ ଦଉଛେ। ଆଉ ଭଲ ଲାଗଲା ହେଲେ ଆମର ୟୁଟ୍ୟୁବ୍ ଚ୍ୟାନେଲ୍କେ ସବସ୍କ୍ରାଇବ୍ କରିଦିଅ, ଲାଇକ୍, ସବସ୍କ୍ରାଇବ୍ ଆଣ୍ଡ ସେୟାର କରିଦିଅ, ଯେନ୍ଟାକି ଆଗେ ଏମିତି ଦବେଇ ଦଅ, ଯେନ୍ଟାକି ଆଗେ ନୂଆ ନୂଆ ଭିଡ଼ିଓ ଆଇବାର୍ ଆପଣକେ ନୂଆ ନୂଆ ଯେନ୍ ଭିଡ଼ିଓ ଡାଲମୁ ଆପଣ ଦେଖିପାରବେ। ଏখানে ସେଥିଲାଗି ଆମେ ଏଇ ଭିଡ଼ିଓଟା ବନାଇଛୁଁ। ଆଉ ଆମେ ଯେନ୍ ଭିଡ଼ିଓ ଦେଖୁଥିଲା, ସେ ଭିଡ଼ିଓ ଦେଖବାର୍ ଲାଗି ଆପଣଙ୍କୁ ଧନ୍ୟବାଦ। ଆଉ ଆମେ ଏତ୍କି କହିକି ଆମେ ଏଇ ଭିଡ଼ିଓକେ ଏଇଠାନେ ଆମେ ଷ୍ଟପ୍ କରୁଛୁ। ଯେନ୍। ସମାପ୍ତ କରୁଛୁ। ଆଗେ ଆଗ ଭିଡ଼ିଓରେ ଦେଖମା, ଆଉ ନୂଆ ଭିଡ଼ିଓରେ ଦେଖମା।